लब्ध्वा कथञ्चिन्नर जन्म दुर्लभम् तत्रापि पुंस्त्वं श्रुतिपारदर्शनम् यस्त्वात्ममुक्तौ नयते तमूढधीः सह्यात्मः स्वं विनिहन्त्यसद्ग्रहात् इति श्लोकस्य किञ्चित् विवरणं वयं दृष्टवन्तः। असद्ग्रहात् इति शब्दः तत्र अस्ति, असद्वस्तुनः ग्रहणात्, सः असद्वस्तु गृहीतवान्, यः असद्वस्तु गृहीतवान् तस्य स्वस्थता कदापि न भवति, सर्वदा अजिटेशन् भवति। असद्वस्तुनः स्वभावः एव एङ्जैटी, अजिटेशन्, डिस्टर्बेन्स्, एतदेव असद्वस्तुनः स्वभावः। बुद्धिः एव स्वयं वदति, अहं यद् आश्रित्य तिष्ठामि तत् मां त्यक्त्वा गच्छति एव। स्व इण्टेलिजेन्स् एव स्वयं बोधयति। अतः अनन्तरं स्वस्थता कथं भवति? असतः उपयोगं कर्तुं शक्यते, किन्तु असद्वस्तुनः आश्रयं वयं कर्तुं न शक्नुमः। यू केनाट् डिपेण्ड् अपान् इट्। You can be healthy, but you cannot be eternally healthy. आरोग्य विषये एव एवं चेत् धनस्य विषये इतोपि किं वक्तुं शक्यते? धनमस्ति, धनस्य उपयोगं वयं कुर्मः, किन्तु तद्धनं सर्वदा तथैव भवति वा? अतः किमपि भवतु, किमपि न भवतु, यत्किमपि गच्छतु, अनकंडीशनल फ्रीडम्, तदेव निरपेक्षं सुखम्। तत् निरपेक्ष सुखम् इत्यस्य वेदान्तशास्त्रे पदं वदन्ति मुक्तिः। मुक्तिः इति पदम् अस्ति। तद् कुत्र अस्ति? तत् आत्मनि एव तदस्ति। तद् भवान् कथं जानाति? वयं प्रतिदिनं सुषुप्तिसमये, निद्रासमये, डीप स्लीप समये वयम् अवगच्छामः, मामपि विना, मम शरीरं विना, मम अहंकारं विना अहं प्रतिदिनं स्वस्थः अस्मि इति प्रतिदिनं अस्माकं सर्वेषाम् अनुभवः अस्त्येव। यथा कस्मिंश्चित् गृहे यजमानं दृष्ट्वा सेवकः वदति, यजमानः भवान् चिन्तां मा करोतु, अहं पश्यामि, भवान् गच्छतु। डीप स्लीप मध्ये मामेव विना पूर्णता अस्ति किल। अतएव भवान् सुषुप्तौ अस्ति वा इति पृच्छति चेत् न इति वदन्ति। एकरीत्या तद् सत्यमेव, कारणं यद् अहम् इति विश्वसिमि तत् पर्सनालिटी तत्र नास्ति। तत् यत् सुखमस्ति, तत् यत् किमपि विना एकं सुखमस्ति। तत् किं दर्शयति इत्युक्ते सर्वं गतं चेदपि सुखं भवत्येव। अतः यथा मरणं प्राप्तुम् इच्छुः मुमूर्षुः, मुमूर्षोः कृते मरणम् एकं सुखम्। मरणम् एकं सुखम् इत्युक्ते आश्चर्यं भवेत्, किन्तु यः शयानः बेड् मध्ये अस्ति, यथा बुभुक्षितः भोजनम् आकांक्षया पश्यति, तथा मरणं प्राप्तुम् इच्छुः मुमूर्षुः मरणं पश्यति। मरणं भवेद्वा, मरणं भवेद्वा इति मरणं एकं नितान्तसुखम् एव। इट् विल् बी सो रिप्लेनिशिङ्ग्, you will be replenished, fulfilled, yataha it takes everything that gives you suffering, yadyad bhavata krite dukhadayi tat sarvam api maranam nishkasayati, shariram gachati, manah gachati, sarvam gachati, kintu marana samaye ekam na gachati, tadeva vadanti ahankarah, eshaha ahankarah न गच्छति मरणे, तदपि गच्छेत् इत्युक्ते
एकम ऐ सर्जरी करणीयम्। यथा कैटरैक्ट ऑपरेशन कुर्वन्ति तादृशम् एकम् ऐ सर्जरी तत्र करणीयम् इति वदन्ति। शरीरे भूत्वा शरीरस्थः भूत्वापि भवान् तदा फ्री भवितुं शक्नोति। तिरुमूलर इति तमिल ज्ञानी सः वदति செத்து திரிந்தாரே செத்துத்தான் பாருமே செத்துத்தான் பாருமே எதது கதம் சம்பவதி மரணம் கதம் பவதி மரணம் பிராப்ய பஷ்யது ஏகாம் கதாம் வதந்தி ராமகிருஷ்ண தேவஸ்ய ஏகா கதா கஷ்டித் புருஷ ஏகம் சுகம் ஆப்பிரிக்கா தேசத்தஹ ஆனீத்தவான் சஹ சுக சம்யக் சம்பாஷணம் கரோதி राम कृष्ण गोविंद सर्वमपि सः शुकः वदति एषः भल्लातकं मुन्द्रीपरिपु ददाति तस्मै मधुरं ददाति एषः शुकः सर्वमपि खादति सम्यक् संभाषणं करोति। एकदिनं एषः पुरुषः तं शुकं दृष्ट्वा उक्तवान् अहं पुनः आफ्रिका देशं गच्छामि भवतः शुकगणे विद्यमानान् शुकान् अहं पश्यामि चेत् किं वदामि इति पृष्टवान्। तदा सः शुकः तारकीट इति वदन्ति बृहत् शुकः सः शुकः वदति किमपि वक्तव्यम् इति नास्ति अत्र अहं पञ्जरे बद्धः अस्मि मम कृते प्रतिवेळं भोजनं लभ्यते किन्तु मम ये गणीयाः शुकाः ते सर्वे भोजनं न प्राप्नुयुः दे हैव टू सर्च फॉर फूड इति स्थितिः अस्ति किन्तु ते स्वतंत्राः सन्ति इति उक्तवान्। एषः पुरुषापि यदा तत्र गत्वा गणस्य शुकान् मिलितवान् तदा एतस्य शुकस्य विषये उक्तवान् एवम् उक्तवान् एवम् अहम् एतं शुकं तत्र पालयन् अस्मि इति सः यदा उक्तवान् बहवः शुकाः शृण्वन्तः आसन् तेषु एका शुकी स्त्री शुकी पतित्वा मरणं प्राप्तवती तत् दृष्ट्वा एतस्य बहु दुःखम् अभवत् ओ वयमेव किल अत्र शाक् दत्तवन्तः इति सः बहु वेदनम् अनुभूतवान्। एवम् अभवत् इति यदा वार्तां पुनः अत्र आगत्य प्रत्यागत्य वनमागत्य एतं शुकं सः निवेदितवान् एवं यदा अहं गतवान् तत्र विषयम् उक्तवान् तदा एका शुकी पतित्वा मरणं प्राप्तवती इति यदा उक्तवान् एषः शुकः पञ्जरस्थः पतित्वा मृतः जातः। एषः आश्चर्यचकितः शाक् प्राप्य तं शुकं पञ्जरतः बहिः यदा स्वीकृतवान् पटपटपटपटपट इति सः शुकः उपरि गत्वा वृक्षस्य शाखायाम् उपविष्टः डयमानः तत्र गतः सः उक्तवान् मम इणैकिळि यः अस्ति सा शुकी मां बोधितवती यत् सापि तत्र मरणं न प्राप्तवती तस्य ज्ञानं विना इत्युक्ते श्रुतिपारदर्शनम् सर्वाणि वेदशास्त्राणि अधीत्यापि सर्वं ज्ञात्वापि यः इन्वर्ड् अकृत्वा यः विचारम् अकृत्वा यत्नं न करोति ततोपि मूर्खः कः इति शङ्करः पृच्छति। यस्तु आत्ममुक्तौ न यतेत मूढधीः यः किमपि न जानाति तं त्यजतु किन्तु ज्ञात्वापि यः स्वानुभवाय एतस्य उपयोगं न करोति सः मूढधीः। सः चतुर्थं श्लोकम् अत्र समापयति। पञ्चमं श्लोकं वयं पश्यामः। इतः कोऽन्वस्ति मूढात्मा यस्तु स्वार्थे प्रमाद्यति दुर्लभं मानुषं देहं प्राप्य तत्रापि पौरुषं।
इतस्कोन्वक्ति मूढात्मा यस्तु स्वार्थे प्रमाद्यति दुर्लभं मानुषं देहं प्राप्य तत्रापि पौरुषं। इतोपि कः मूर्खः स्वार्थे प्रमाद्यति इत्युक्ते तत्र अर्थद्वयम् अस्ति। परम पुरुषार्थ प्राप्तिं विना यः ज्ञान प्राप्तिं विना यः प्रमादं करोति प्रमादं अनुभवति। प्रमाद शब्दः संस्कृते विद्यमानः एकः शब्दः। तमिळ भाषायां प्रमाद शब्दस्य अर्थः भवतः भाषणं बहु प्रमादमस्ति इत्युक्ते बहु उत्तमम् इति अर्थः। संस्कृते तस्य अर्थः एवं नास्ति। प्रमादः इत्युक्ते दोषः खलनम् इति अर्थः। मृत्युः प्रमादो मृत्युरित्याह इति वदन्ति। प्रमादः एकः दोषः। प्रमादशब्दस्य अर्थः तमिळ्भाषायामपि पूर्वतनतमिळ्भाषायामपि द्रष्टव्यं। समान अर्थः कुत्रापि अस्ति वा इति वयं न जानीमः। अतः तादृश अर्थः नास्ति। संस्कृते कथम् एवम् आगतम् इति वयं न जानीमः। प्रमादः इत्युक्ते स्खलनं, कन्फ्यूषन्, सम्भ्रमः, सम्भ्रमजनकम् आसीत्, अज्ञाने पतनम् इत्यर्थः। स्वार्थे प्रमाद्यति यः, अन्य अर्थः यः अहङ्कारकारणेन शरीर अभिमानेन परमार्थं त्यक्त्वा लघु लघु कार्येषु मनः दत्त्वा अवधानं कृत्वा तदर्थं स्वस्य जीवनं सम्पूर्णतया नष्टं करोति ततोपि मूढः कः भवितुम् अर्हति। मनुष्य जन्म प्राप्य पौरुषेण विल्, पौरुषम् इत्यस्य अर्थः विल् इति वयं वदामः। विल् उपयुज्य वयं जीवनस्य सर्वाणि लौकिककार्याणि साधयामः। पठनार्थं पठने प्रथमस्थानं प्राप्तव्यं चेदपि कीदृशपरिश्रमः भवति, अथवा उद्योगः प्राप्तव्यः इत्युक्ते तदर्थं कीदृशं परिश्रमं वयं कुर्मः इत्युक्ते तत् पौरुषम् अस्माकं न, सा ईश्वरस्य इच्छाशक्तिः एव। किमर्थं तत् तथा अस्ति इत्युक्ते अज्ञानकारणेन लिमिटेशन् अन्तः तत् पौरुषं बद्धम् अस्ति। अतः पौरुषेण प्रयत्नेन इति वदन्ति। पौरुषप्रयत्नं कृत्वा योजनीया शुभे पथि, भवान् पौरुषं प्रयत्नं कृत्वा भवतः विल् विल् बि अन्लाक्ड्, इट् ईस् रिलीस्ड् फ्रम् द प्रिसन् आफ् ईगो। तदा अहङ्कार कारागृहात् तत् पौरुषं मुक्तं भवति, तदा एव तस्य नाम पौरुषम्। सायणाचार्यस्य वेदभाष्यं, वेदभाष्ये वदति पौरुषम् इत्युक्ते केवलं पुरुषस्य इति मात्रं न, तादृशपौरुषं यस्याः अस्ति सा महिला अपि श्मश्रुवान् पुरुषः, श्मश्रुयुक्तपुरुषः इति सायणाचार्यः वदति। इत्युक्ते पौरुषस्य प्रयोजनं किम् इत्युक्ते भवन्तं पौरुषं मुक्तं करोति, टु मेक् यू फ्री। ईगो ग्रहात्, अहङ्कारस्य ग्रासात् भवन्तं रिलीस् करोति, सत्यस्य आश्रयं कर्तुं भवन्तं प्रेरयति, उपासनां कर्तुं भवन्तं चोदयति, आत्मविचारं कर्तुं भवते मार्गं दर्शयति, त्यागं कर्तुं भवन्तं प्रेरयति। एवं पुरुषस्य स्वभावः, एतदेव पौरुषम् इति। एतत् किमर्थं भवति इति शङ्कराचार्यः ईशावास्योपनिषदि वदति, अविद्यादोषेण विद्यमानस्य आत्मनः तिरस्करणात् आत्महनः आत्महनः सर्वे इति शङ्कराचार्यः वदति। अतः विद्यमानस्य आत्मनः तिरस्करणात् पूर्वश्लोके यदा सः उक्तवान् आत्मः भवति, अतः पौरुषेण प्रयत्नेन उद्धरेत् आत्मनात्मानम् इति अग्रेपि सः वक्ष्यत्। अतः यदि तादृशं प्रयत्नम् अकृत्वा भवान् तिष्ठति, भवतः अपेक्षया
मूर्खः कः इतः कोन्वस्ति मूढात्मा यस्तु स्वार्थे प्रमाद्यति दुर्लभं मानुषं देहं प्राप्य तत्रापि पौरुषम् एवं पौरुषं प्राप्य वयम् अस्माकं जीवनं व्यर्थं कुर्मः वा अस्माकं जीवनस्य बहूनां जन्मनाम अन्ते एतादृशम् एकं दुर्लभं मानुषं देहं वयं प्राप्य एतस्य व्यर्थं वैयर्थ्यं न सहते ऋषिः शंकरः अतः सः वदति भवतः जीवनं व्यर्थं न करोतु इति पंचमं श्लोकं अत्र सः समापयति एतं श्लोकं वयम् एकवारं पुनरुच्चारयामः इतः कोन्वस्ति मूढात्मा यस्तु स्वार्थे प्रमाद्यति दुर्लभं मानुषं देहं प्राप्य तत्रापि पौरुषम् इति सः पंचमं श्लोकं वदति अग्रिमं श्लोकं वयं पश्यामः षष्ठः श्लोकः वदन्तु शास्त्राणि यजन्तु देवान् कुर्वन्तु कर्माणि भजन्तु देवताः आत्मैक्यबोधेन विना विमुक्तिः न सिध्यति ब्रह्मशतांतरेपि शंकरः वदति न केचन जनाः वदेयुः न न न न न वयम् एतत् सर्वं व्यर्थं न कुर्मः सर्वं शास्त्रं वयं पठितवन्तः एव वयं सर्वाणि शास्त्राणि पठितवन्तः वयं वेदाध्ययनं कृतवन्तः वयं वेदं पठितवन्तः काव्यं पठितवन्तः व्याकरणं पठितवन्तः नव्यन्यायं पठितवन्तः पुरातनन्यायं पठितवन्तः वदन्तु शास्त्राणि यजन्तु देवान् सर्वान् देवान् वयं क्रमेण पूजयामः विनायकचतुर्थीतः आरभ्य सर्वानपि उत्सवान् वयं नियमितरीत्या आचरन्तः मह अस्माकं देवानां पूजने कोऽपि लोपः एव क्रियमाणः नास्ति अतः भवान् यावन्ति वा शास्त्राणि पठतु यजन्तु देवान् कुर्वन्तु कर्माणि रिचुअलिस्टिकली सर्वाणि कर्माणि अपि कर्मानुष्ठानमपि वयं न त्यजामः सर्वं करोतु भजन्तु देवताः देवतानाम् आराधनं करोतु यत्किमपि करोतु यत्किमपि करोति चेदपि तत्तत् फलं लभ्यते शास्त्राध्ययस्य फलमस्ति देवताराधनस्य फलमस्ति कर्मानुष्ठानस्य फलमस्ति किन्तु वयं न इति न वदामः किन्तु भवान् यद् आत्यन्तिकतया इच्छति मुक्तिः इति यद् भवान् कामयते तां मुक्तिम् एतैः वस्तुभिः भवान् प्राप्तुम् एतैः कार्यैः भवान् प्राप्तुं न शक्नोति यदि कश्चित् वदति इति चिन्त्यताम् अहं ट्राफिक् रूल्स् अनुसृत्य मार्गे क्रमेण गच्छन् अस्मि इति कारणेन अहं कदापि मोक्षं न प्राप्नोमि नियमपालनं करोमि सर्वदा सिग्नल् अस्ति रेड् सिग्नल् अस्ति चेत् अहं क्रमेण तिष्ठामि हेल्मेट् धरामि सर्वान् मार्गनियमान् पालयति चेत् आरक्षकः भवन्तं न गृह्णाति अथवा कोर्ट् भवन्तं किमपि न पीडयति अथवा भवतः अपघातः न भवति एतत् सर्वं भवान् करोति चेत् भवान् मुक्तिं न प्राप्नोति यथा एतैः व्यवहारैः मुक्तिः न भवति तथैव एतैः कर्मानुष्ठानैः भवान् मोक्षं न प्राप्तुं शक्नोति एवमेव इहलोके परलोके च सुखाय एतानि कार्याणि सर्वाणि विहितानि सन्ति देव मीराबाय् कबीर् सर्वे वदन्ति रिचुअलिस्टिक् रिचुअल् सर्वं प्रोविशनल् वेल्यू एव ते अस्माकं प्रैम् पर्स्यूट् भवितुं न अर्हति अतः तेषाम् इति मूल्यमस्ति एव किन्तु अस्माकं जीवनस्य परमं लक्ष्यं साधयितुम् एते उपकाराय न भवति तर्हि किं करणीयम् एक एव मार्गः आत्मविचारः करणीयः
आत्मविचारं कृत्वा सः आत्मा एव मम स्वरूपम् इति ज्ञानं दृढं कृत्वा तिष्ठति चेदेव, तत्र तिष्ठति चेदेव विमुक्तिः। देवतालोकगमनेन न अनुष्ठानं करोति चेदपि मुक्तिः न। आत्मविचारः करणीयः एव, जीवनस्य अन्ततो गत्वा उद्देशः अपि आत्मविचारः एव, तदर्थमेव सर्वमपि क्रियते। रामकृष्णपरमहंसस्य जीवने तस्य अमुदमुळिगळ् इति यदस्ति तस्य सङ्ग्रहं यः लिखितवान् महेन्द्रनाथगुप्तः, तेन सह एक वैयक्तिक संवादसमये एकस्याः भक्तायाः विषये उल्लेखं कुर्वन् महेन्द्रनाथगुप्तमहोदयः रामकृष्णदेवस्य व्यवहारं जीसस् क्रैस्ट् व्यवहारेण सह तुलनां कुर्वन् उक्तवान्। सः उक्तवान् जीसस् क्रैस्ट् एका मार्ता इति एका मेरी इति द्वय सहोदर्यौ, तयोः गृहं गच्छति। तदा मेरी येशुक्रिस्तोः समीपे एव उपविष्टा, किमपि कार्यं कर्तुम् अशक्नुवति, तद्ध्यानरता एव उपविष्टा। मार्ता पाकशालायां तस्मै अपेक्षितं सर्वमपि करोति स्म। तदानीं सा मार्ता आगत्य पृच्छति, एषा किमपि पाकशालायां कार्ये साहाय्याय न भवति, एतत् कथं साध्यम्? तदा येशुक्रिस्तु त्रीणि वाक्यानि उक्तवान्, सा भाग्यवती, ईश्वरस्य प्राप्तिः एव मनुष्यजीवनस्य लक्ष्यम्, सा तत् करोति। अतः यावन्ति वा कर्माणि करोतु, किन्तु अन्ततो गत्वा ईश्वरप्राप्तिः एव मनुष्यः मनुष्यस्य अभिमतम् इति सः उक्तवान् इति सः चरित्रे वर्णयति। अतः एव शङ्करः अस्मिन् श्लोके आत्मैक्यबोधेन विना विमुक्तिः न सिद्ध्यति ब्रह्म शतान्तरेपि, शतान् ब्रह्म शतान्तरेपि, ब्रह्मदेवस्य शतं ब्रह्मदेवानां कालः इत्युक्ते चिन्त्यतां कियत् दीर्घम् अस्ति। अस्माकं षण्मासाः देवानाम् एकदिवासमयः, अन्य षण्मासाः देवानाम् एकरात्रिकालः। इदानीम् उत्तरायणपुण्यकालः, देवाः सर्वे उत्थाय दन्तधावनं कुर्वन्तः स्युः, तेषाम् इदानीं दिवासमयः। एवं शतं मानुषवर्षाणि एकं देववर्षम् इति वदामः, एवं शतं देववर्षाणि ब्रह्मदेवस्य एकम् एकः दिवासमयः। एवं गणनां कृत्वा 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 गच्छामः चेत् शतं ब्रह्मदेवानाम् आयुः इत्युक्ते तत् कियत् दीर्घं भवेत् इति चिन्तयतु। किमर्थं वदति एतावत् ब्रह्मशतान्तरेपि इत्युक्ते, यावत् पर्यन्तं वा भवान् कर्माणि कुर्वन् भवतु, आत्मविचारं विना न लभ्यते, तदेव परमम् इति सः अस्मान् बोधयति। एषः विचारः एव सर्वकार्यस्य अपि टर्मिनस् अस्ति, प्राप्तव्यं लक्ष्यम्। उपनिषदि वदति सा काष्ठा सा परा गतिः, तदनन्तरं पुनः ततः अग्रे गमनं नास्ति, तत्रैव अवसन्नं भवति। यत्किमपि करोतु, यत्किमपि कार्यं करोति चेदपि एतैः सर्वैः कर्मभिः अन्तः विद्यमानं तत् वस्तु न प्रकाशते। मुण्डकोपनिषद् वदति नास्ति अकृतः कृतेन। अतः सामान्यतया पश्यामः चेत् सर्वस्य अपि कालः अपेक्षितः। केचन जनाः किमपि कर्मानुष्ठानं विना उपविशन्ति, यत्किमपि न कुर्वन्ति, अलसाः भवन्ति अथवा स्वकार्यैकदृष्टयः भवन्ति, तान् दृष्ट्वा भवान् साधनां करोतु, भवान् कर्मयोगं करोतु, कर्म करोति कर्मयोगरूपेण करोतु, कर्मरोगरूपेण वा कर्मद्रोहरूपेण वा मा करोतु, कर्मयोगं करोतु, जपं करोतु, ध्यानं करोतु,
मन्दिर प्रदक्षिणं करोतु, स्नानं करोतु, अर्चनां करोतु, एवं वदन्ति। किन्तु मनुष्य स्वभावः कः? यदि किञ्चित् आरम्भं करोति तत्रैव सः लग्नः भूत्वा तिष्ठति। पुनः तं दृष्ट्वा वदति, सुत्रिवन्दु मुणुमुणुन्नु सोल्लु मन्त्रं एतडा, तिरुमूलर् तदेव वद, शिववाक्ये तदेव वदति। पुनः पुनः किं मुणुमुणु मुणुमुणु इति वदति? रक्तकल्लु पेशुमो नाथन् उल्लिरिक्कये, नाथः अन्तः अस्ति, भवान् बहिः एकं शिलां रूपं स्थापयित्वा तत्र पूजां कुर्वन् अस्ति चेत्, अस्माकं सम्प्रदायस्य क्रमः एव अतीव विशिष्टः क्रमः। भवन्तं करोतु इति प्रेरयति, करोति तत्रैव सक्तः भवति चेत् पुनः भवन्तं ततः उत्थापयति, एतेन भवान् परमार्थं प्राप्तुं न शक्नोति। एतद् भवन्तम् एकस्य अग्रे नयति तावदेव, किन्तु ब्रह्मशतान्तरेपि भवान् मुक्तिं न प्राप्त। अतः तं जागरयितुमेव वदति, भवान् अन्तः न पश्यति, सर्वदा बहिरेव भवान् पश्यन् पराक् पश्यति। तमिळ्भाषायां पराक् पाकरा इति, सामान्यतया तमिळ्भाषायां प्रयुज्यमान वेदान्तशब्दः पराक् पश्यति, प्रत्यक् पश्यतु, प्रत्यगात्मानम् ऐक्षत इति उपनिषदि विद्यमानशब्दः पराक् इति शब्दः। अतः बहिरेव भवतः दृष्टिः, भवतः दृष्टिम् अन्तर्मुखां कृत्वा भवान् विचारं करोतु, अहं कः, मम स्वरूपं किम् इति भवान् विचारं करोतु। तत्र पुनः भवान् अहङ्कारं मा अनुभवतु, सर्वैः कर्मभिः भवान् उत्तीर्णः न भवति, कोऽपि न उद्धर्तुं भवन्तम् उद्धर्तुं न शक्नोति। अग्रिमश्लोके कर्म न, वेदाः न, देवाः न, देवताः न, तर्हि आत्मैक्यबोधेन विना विमुक्तिः न भवति। तर्हि पृच्छति धनेन भवति वा इत्युक्ते अग्रिमश्लोके तद्विषये सः वदति। एकवारं षष्ठं श्लोकम् उच्चार्य वयम् अग्रे गच्छामः। वदन्तु शास्त्राणि यजन्तु देवान्, कुर्वन्तु कर्माणि भजन्तु देवताः, आत्मैक्यबोधेन विना विमुक्तिः न सिध्यति ब्रह्मशतान्तरेपि इति षष्ठः श्लोकः। अग्रिमः सप्तमः श्लोकः, अमृतत्वस्य नाशास्ति वित्तेनेत्येव हि श्रुतिः, ब्रवीति कर्मणो मुक्तेः अहेतुत्वं स्फुटं यतः। अमृतत्वस्य नाशास्ति वित्तेनेत्येव हि श्रुतिः, ब्रवीति कर्मणो मुक्तेः अहेतुत्वं स्फुटं यतः। एतत् यत् अमृतत्वम् इति अस्ति, प्रत्यगात्मानमैक्षत आवृत्तचक्षुः अमृतत्वमिच्छन्, अमृतत्वं द्रष्टुमिच्छन् सः स्वदृष्टिं परिवर्त्य अन्तः पश्यति चेत् यद् अमृतत्वमस्ति, आशा नास्ति, अमृतत्वं भवान् वित्तेन प्राप्तुं न शक्नोति। कियदपि धनं सम्पादयतु भवान् तस्य सुखम् अनुभवति, किन्तु अमृतत्वं प्राप्तुं न शक्नोति। ब्रवीति कर्मणो मुक्तेः अहेतुत्वं फुटं यतः, कर्मणः मुक्तिः मुक्तेः एतत् सर्वं हेतुः कारणं न भवति, करणानुसारं तद् लिमिटेड् भवति। बृहदारण्यक उपनिषदः भाष्ये शङ्कराचार्यः एकम् उत्तमं विषयं वदति, प्राक् ब्रह्मविज्ञानादपि सर्वो जन्तुः ब्रह्मत्वात् सर्वभावापन्नः। ब्रह्मविज्ञानात् प्रागपि, ब्रह्मज्ञानप्राप्तितः पूर्वमपि सर्वः अपि जन्तुः ब्रह्मत्वात्। कीदृशम् एकं दर्शनम् अस्माकं ऋषीणाम् इति पश्यतु, सः ब्रह्मस्वरूपमेव अस्ति, तत् केवलम्
अज्ञान कारणेन आवृतम अस्ति इति कारणेन सः न जानाति सर्वभावापन्नः सर्वभावं सः आपन्नः अस्ति इति शंकरः वदति अतः एतत् ज्ञानम् इति यदस्ति तत् भवान् यत् किमपि करोतु धनेन कर्मणा वेदेन भवान् प्राप्तुं न शक्नोति आशा एव नास्ति चान्स् एव नास्ति इति एतत् भवान् ग्रहीतुं न अस्माकं ऋषयः एतत् सर्वं बहु सम्यक् ज्ञातवन्तः जीवनस्य गमनं कथं भवति कियत् दूरं वयं धावितुं शक्नुमः एतस्य सर्वस्य एक सीमा अस्ति इति ते जानन्तः अस्माकं सर्वेषामपि मार्गदर्शनं कुर्वन्ति एषः सप्तमः श्लोकः अमृतत्वस्य नाशास्ति वित्तेनेत्येव हि श्रुतिः ब्रवीति कर्मणो मुक्तेः अहेतुत्वं स्फुटं यतः इति सप्तमः श्लोकः अग्रिम श्लोकः अग्रे किं करणीयम् इति शंकरः वदति श्लोकम् अष्टम श्लोकं वयं वदामः अतो विमुक्त्यै प्रयतेत विद्वान् संयस्त बाह्यार्थ सुख स्पृहस्सन् संतं महांतं समुपेत्य देशिकं तेनोपदिष्टार्थ समाहितात्मा अतो विमुक्त्यै प्रयतेत विद्वान् अतः अन्यत् किमपि करोमि इति चिन्तनं सर्वं परित्यजतु विमुक्त्यै प्रयतेत विद्वान् विद्वान् जनः किं निमित्तं प्रयतेत विमुक्त्यै प्रयतेत अन्य किमपि उपायं कृत्वा प्राप्तुं शक्नोमि वा इत्येव मनुष्यमनः अन्विष्यति कोऽपि उपायः एतस्य आल्टर्नेट् भवितुं नार्हति विमुक्त्यै प्रयतेत विद्वान् विमुक्तिनिमित्तं भवान् प्रयत्नं करोतु विमुक्तिः इत्युक्ते किं सरलतया एकम् उदाहरणं वक्तव्यं चेत् कश्चन प्रकोष्ठे रात्रौ निद्राति एकाकी अस्ति एकः लघुदीपः तत्र ज्वलन् अस्ति निद्रायां सः स्वप्नं पश्यति स्वप्ने कोऽपि तं सम्यक् ताडयति पीडयति हस्ते व्रणः रक्तं स्रवति मस्तकं भग्नं हा इति शब्दं कुर्वन् यदा सः उत्थाय उपविष्टवान् केवलं तस्मिन् प्रकोष्ठे सः एव अस्ति अन्यः कोऽपि नास्ति तदानीं तस्य अन्तस्ताद् एकः भावः आगच्छति हा सा एव तृप्तिः मुक्तिः इति सरलतया सिद्भवानन्दस्वामिनः विवरणे स्वामिनः वर्णयन्ति अतः मुक्तिः इत्युक्ते तदेव उद्दिष्टम् अस्ति मुक्तिकारणेनैव भवान् परिपूर्णतया स्वतन्त्रः भवितुं शक्नोति अस्मिन् श्लोके किं करणीयं संयस्त बाह्यार्थ सुखस्पृहः सन् बाह्यार्थसुखं स्पृहां सर्वमपि संत्यज्य सर्वमपि त्यक्त्वा किं करणीयं संतं महांतं समुपेत्य देशिकम् अतीव श्लोकस्य सौन्दर्यमस्ति तेनोपदिष्टार्थ समाहितात्मा श्लोकस्य अत्यन्तं माधुर्यमस्ति संतं सत्पुरुषः यः अस्ति सद्वस्तुनि लीनः जनः संतं महांतं समुपेत्य तस्य महापुरुषस्य समीपं गत्वा महापुरुषस्य समीपं गत्वा इत्युक्ते स्कैप् द्वारा न समीपं गत्वा समुपेत्य देशिकं देशिकः वेदान्तदेशिकः इति वदामः देशिकः इत्युक्ते गुरुः तस्य शब्दस्य अर्थः दिशति आत्मज्ञानं दिशति इति सः देशिकः अन्तर्यामी रूपेण विद्यमानं तद् वस्तु एव बहिरागत्य दर्शयति गुरुः इत्युक्ते कः अन्तः विद्यमानं वस्तु एव बहिरागत्य उपदिशति उपदेशः सामान्यतया कथं भवति उपदेशः वाग्रूपेणैव भवति
वागेव कार्यं करोति किन्तु तद् कथं कार्यं करोति इत्युक्ते वाक्किरंद निरैंद निन्द्रदोर वाक्य पुरुल अंतः गत्वा इन्नर एसेंस तद् नेक्टरिंग एसेंस यदस्ति तद् आउटर आउटर क्रस्ट फॉल्स शब्दः इति बाह्यं पतति अंतः विद्यमानं तद् नेक्टरिंग एसेंस इट जस्ट ऊसस आउट यथा चाकलेहस्य अंतस्तात् तद् बहिरागच्छति तद्वत् तद् एसेंस बहिरागच्छति तद् किं करोति गुरोः उपदेशः किं करोति शब्दरूपेण अंतः गत्वा हृदयं प्रविश्य तत्र पूर्वमेव एतद् एसेंस अस्ति गुरो उपदेशः एसेंस न ददाति किन्तु अंतः विद्यमानं तद् एसेंस गत्वा तद् स्पृष्ट्वा तद् शब्दाः गत्वा पतन्ति दूरं गच्छन्ति तत्र गत्वा पदानि लयं प्राप्नुवन्ति पदानां प्राधान्यं न तत्र यद् एसेंस अस्ति तदेव तस्य शिष्यस्य गुरोः उपदेशेन सह समाधि अनुभवः भवति समाधि इत्युक्ते भिन्न भिन्न संदर्भेषु भिन्न भिन्न अर्थाः उच्यन्ते ट्रांस इति वदन्ति भिन्न भिन्न अर्थाः सन्ति किन्तु अथवा भाष वेदांत शास्त्रे असंप्रज्ञातं संप्रज्ञातं इत्यादिकं वदन्ति किन्तु भगवत्पादाः गीता भाष्ये समाधिः इत्यस्य अर्थं एवं वदन्ति समाधिः आत्मा इति वदति समाधि इत्युक्ते आत्मा एव समाप्तम् अन्यत् किमपि नास्ति मनः कुत्र गुरोः उपदेशसमये मनः आत्मनि स्थितं भवति स्वरूपे उपविशति अतः भवान् गुरुम् उपसर्प्य आत्मविचारं कृत्वा भवन्तं तेनोपदिष्टार्थ समाहितात्मा भवान् समाहितः भूत्वा समाधिं प्राप्य आत्मानं अवगत्य भवन्तं उद्धरतु इति अग्रिमश्लोके शंकरः वदति भवन्तं उद्धर्तुम् अन्य कोऽपि न भवति भवानेव भवन्तं उद्धरेत् इति अग्रिमश्लोके सः वदति अष्टमश्लोकम् एकवारम् उक्त्वा अग्रिमश्लोकं गच्छामः अष्टमश्लोकः अतो विमुक्त्यै प्रयतेत विद्वान् सन्यस्त बाह्यार्थ सुखस्पृहस्सन् संतं महांतं समुपेत्य देशिकं तेनोपदिष्टार्थ समाहितात्मा नवमः श्लोकः उद्धरेदात्मनात्मानं मग्नं संसारवारिधौ योगारूढत्वमासाद्य सम्यक् दर्शन निष्ठया उद्धरेत आत्मना आत्मानं मग्नम् एतदेव गीतायाम् अस्ति उद्धरेत आत्मनात्मानं नात्मानं अवसादयेत् इति सः वदति अवसादनं मा करोतु अवसादनं इत्युक्ते शिथिलीकरणं शदल विशरण गति अवसादनेषु इति शदल धातोः अर्थः निषीदति उपनिषत् इति शब्दः अपि तस्मादेव धातोः निष्पन्नः समानम् अवसादनम् इत्यपि तस्य एकः अर्थः धात्वर्थः विशरण गति अवसादनेषु अवसादनं नाम तलर्चि शिथिलीकरणं भवन्तं भवान् मा अवसादयतु उद्धरेत् आत्मना आत्मानं भवानेव भवतः बंधुः अस्ति भवानेव भवतः कृते अस्ति अन्यः कोऽपि नास्ति भवानेव भवतः कृते अस्ति माता नास्ति पिता नास्ति नास्ति बंधुः सहोदरः अर्थं नास्ति गृहं नास्ति तस्माद् जाग्रत जाग्रत इति वदति अतः कीदृश सरलः श्लोकः माता नास्ति भवतः रक्षणार्थं कोऽपि नास्ति करुणया ऋषयः वदन्ति क्रन्दन्ति
एतत् मनोनियमनं कृत्वा यस्मिन् सन्दर्भे करणी माता नास्ति इत्यस्य अर्थः भवन्तम् अन्ततो गत्वा उद्धर्तुम् अन्यः कोऽपि न शक्नोति। मनोनियमनं कृत्वा परिपाकं कृत्वा परमार्थसाहाय्यं कर्तुं कोऽपि नास्ति। भवानेव भवतः मित्रम् उत्तिष्ठ, नो चेत् भवानेव भवतः शत्रुः भवति। अतः अत्र भगवत्पादाः क्लारिफै कुर्वन्ति किं करणीयं, योगारूढत्वम् आसाद्य। योगारूढः इति एकः विशिष्टः शब्दः, यथा केचन शब्दाः सन्ति कर्मयोगी, योगारूढः, स्थितप्रज्ञः, योगी, एते सर्वे प्रायेण पर्यायाः शब्दाः। योगारूढत्वं भवान् आश्रित्य तिष्ठतु। योगारूढत्वम् इत्युक्ते किं, गीतायामपि कृष्णः योगारूढस्य विषये वदति, यदा हि नेन्द्रियार्थेषु न कर्मसु अनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढः तदोच्यते। एषा एका स्थितिः, यदा इन्द्रियार्थेषु कर्मसु किमपि कर्म कर्तुम् उत्साहः नास्ति, केचन जनाः किमपि कर्म कर्तुम् उत्साहः नास्ति इत्युक्त्वा प्रातःकालतः टी वि दृष्ट्वा सीरियल् दृष्ट्वा उपविशन्ति, किमपि कर्म कर्तुम् उत्साहः नास्ति, किन्तु स्वस्य समयम् एवं यापयति, एवं न, सा काचित् स्थितिः, यदा हि नेन्द्रियार्थेषु न कर्मसु अनुषज्यते। एतत् कथं प्राप्यते, केवलं ग्रेस् द्वारा, गिफ्ट् द्वारा एषा स्थितिः न लभ्यते। सर्वसङ्कल्पसन्न्यासी यः अस्ति सः योगारूढः इति वर्णयति। तां स्थितिं सम्यक् दर्शननिष्ठया, सम्यक् दर्शननिष्ठा इत्युक्ते केवलम् एक ग्लिम्स् न, सकृत् न, एकवारं न, यू हेव् टु ओन् इट्। ज्ञानस्य स्पष्टता भवति, एकवारम् आगत्य गतम् इति न, तत्र योगारूढः भवतु। तत्तु लघु लघु मार्गैः सिद्धं न भवति, निरन्तर अभ्यासेन। यू हेव् टु ओन् इट् वित् युवर् इण्टेलिजेन्स्। किमपि स्पेशल् प्रासेस् द्वारा प्राप्तुं प्रयत्नं मा करोतु। योगारूढत्वं निरन्तर अभ्यासेन भवान् प्राप्नोतु इति चित्त। तर्हि कर्माणि किं कुर्वन्ति, चित्तस्य शुद्धिनिमित्तमेव कर्माणि सन्ति। चित्तशुद्धं, चित्तं शुद्धं कर्तुमेव अन्यानि सर्वाणि कर्माणि सन्ति। केचन कोऽपि न अङ्गीकरोति, सर्वे वदन्ति मम मनः शुद्धमेव, कोऽपि मम मनः अशुद्धम् इति कोऽपि वदति वा, कोऽपि न वदति, सर्वे वदन्ति मम मनः सर्वं शुद्धमेव। सत्सङ्गे भागं गृह्णातु इति वदति चेदपि सत्सङ्गे भागग्रहणं सर्वं मुख्यं न, मनः शुद्धं भवतु। मनः शुद्धम् इत्युक्ते मनःशुद्धिः तादृश सरलं कार्यम् इति चिन्तयन्ति, किन्तु तदेकं परमं कार्यमपि अस्ति। मनः शुद्धमस्ति चेत् पर्याप्तम् इति कथनेन कः लाभः। अतः कर्मणां स्थानं किम् इति अग्रिमे दशमे श्लोके सः वदति। एकवारम् एतं नवमं श्लोकम् उक्त्वा वयम् अग्रे गच्छामः। उद्धरेदात्मनात्मानं मग्नं संसारवारिधौ योगारूढत्वमासाद्य सम्यक् दर्शननिष्ठया इति नवमः श्लोकः। दशमः श्लोकः, सन्न्यस्य सर्वकर्माणि भवबन्धविमुक्तये यत्यतां पण्डितैर्धीरैः आत्माभ्यास उपस्थितैः। एतस्य श्लोकस्य विवरणं वयम् अग्रे पश्यामः। नमस्कारः।